अथ श्री श्रीनिवास स्तोत्रम् प्रातः स्मरामि रमया सह वेंकटेशम् मंदस्मितं मुखसरोरुहकान्तिरम्यम् माणिक्यकान्तिविलसन्मुकुटोर्ध्वपुण्ड्रम् पद्माक्षलक्षमणिकुण्डलमण्डिताङ्गम् प्रातर्भजामि कररम्य सुशंखचक्रम् भक्ताभयप्रदकटिस्थलदत्तपाणिम् श्रीवत्सकौस्तुभलसन्मणिकाञ्चनाढ्यम् पीतांबरम् मदनकोटिसुमोहनांगम् प्रातर्नमामि परमात्मपदारविन्दम् आनंदसांद्रनिलयम् मणिनूपुराढ्यम् एतत् समस्त जगतामिति दर्शयन्तम् वैकुंठमत्र भजताम् करपल्लवेन व्यासराज इति प्रोक्तम् श्लोकत्रयमिदं शुभम् प्रातः काले पठेद्यस्तु पापेभ्यो मुच्यते नरः इति श्री व्यासराज इति विरचित श्रीनिवास स्तोत्रम् संपूर्णम् श्रीकृष्णार्पणमस्तु।